श्रीरुद्रनमकं षष्ठानुवाक। नमो ज्येष्ठाय च नमो ज्येष्ठाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः कनिष्ठाय च नमः कनिष्ठाय च नमः पूर्वजाय च पूर्वजाय च पूर्वजाय च परजाय च नमो परजाय च नमो परजाय च नमो मध्यमाय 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 चापगल्भाय च नमो चापगल्भाय च नमो चापगल्भाय च नमो जघन्याय च जघन्याय च जघन्याय च बुद्धियाय च नमः बुद्धियाय च नमः बुद्धियाय च नमः सोऽभ्याय च सोऽभ्याय च सोऽभ्याय च प्रतिसर्याय च नमो प्रतिसर्याय च नमो प्रतिसर्याय च नमो याम्याय च याम्याय च याम्याय च क्षेम्याय च नमः क्षेम्याय च नमः क्षेम्याय च नमः उर्वर्याय च उर्वर्याय च उर्वर्याय च खल्याय च नमः खल्याय च नमः खल्याय च नमः श्लोक्याय च श्लोक्याय च श्लोक्याय च वसान्याय च नमो वसान्याय च नमो वसान्याय च नमो वन्याय च वन्याय च वन्याय च कक्ष्याय च नमः कक्ष्याय च नमः कक्ष्याय च नमः श्रवाय च श्रवाय च श्रवाय च प्रतिश्रवाय च नमः प्रतिश्रवाय च नमः प्रतिश्रवाय च नमः आशुषेणाय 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 चाशुरथाय च नमः चाशुरताय च नमः चाशुरताय च नमः शूराय च शूराय च शूराय च वभिन्दते च नमो वभिन्दते च नमो वभिन्दते च नमो वर्मिणे च वर्मिणे च वर्मिणे च वरूथिने च नमो वरूथिने च नमो वरूथिने च नमो बिल्मिने च बिल्मिने च बिल्मिने च कवचिने च नमः कवचिने च नमः कवचिने च नमः श्रुताय च श्रुताय च श्रुताय च श्रुतसेनाय च श्रुतसेनाय च श्रुतसेनाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चासुरताय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्बिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च